We are chanting Patanjali Yoga Sutras. Now I will be chanting the third chapter, which is called as Vibhuti Padaha. Listen attentively. Om Shri Patanjali Mahamunaye Namaha. अथ विभूतिपादः सूत्र 1 देशबन्धचित्तस्य धारणा तत्र प्रत्यय एकतानता ध्यानम् तदेव अर्थमात्रनिर्भासं स्वरूपशून्यम् इव समाधिः त्रयम् एकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयम् अन्तरङ्गं पूर्वेभ्यः तदपि बहिरङ्गं निर्बीजस्य व्युत्थाननिरोधसंस्कारयो अभिभव प्रादुर्भावो निरोधक्षणचित्तान्वय निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारात् सूत्र 11 सर्वार्थता एकाग्रतयो क्षय उदयौ चित्तस्य समाधिपरिणामः ततः पुनः शान्त उदितौ तुल्यप्रत्ययौ चित्तस्य एकाग्रता परिणामः एतेन भूतेन्द्रियेषु धर्मलक्षण अवस्था परिणामा व्याख्याता शांत उदित अव्यपदेश्य धर्म अनुपाति धर्मी क्रम अन्यत्वं परिणाम अन्यत्वे हेतुः परिणामत्रय संयमात् अतीत अनागत ज्ञानम् शब्द अर्थ प्रत्ययानाम् इतरेतर अध्यासात् संकर तत्प्रविभाग संयमात् सर्वभूतऋत ज्ञानम् संस्कार साक्षात्करणात् पूर्वजाति ज्ञानम् प्रत्ययस्य परचित्त ज्ञानम् न च तत्सालम्बनं तस्य अभिषयी भूतत्वात् सूत्र 21 काय रूप संयमात् तद्ग्राह्य शक्ति स्तंभे चक्षु प्रकाश असंप्रयोगे अंतर्धानम् एतेन शब्दादि अंतर्धानम् उक्तम् सोपक्रमं निरुपक्रमं च कर्म तत्संयमात् अपरांत ज्ञानम् अरिष्टेभ्य वा मैत्र्यादिषु बलानि बलेषु हस्ति बलादीनि प्रवृत्ति आलोक ज्ञासात् सूक्ष्म व्यवहित विप्रकृष्ट ज्ञानम् भुवन ज्ञानं सूर्य संयमात् चंद्रे ताराव्यूह ज्ञानम् ध्रुवे तद्गति ज्ञानम्
नाभिचक्रे कायव्यूहज्ञानम् सूत्र 31 कंटकोपे क्षुत्पिपासा निवृत्तिः कूर्मनाड्यां स्थैर्यम् मूर्धज्योतिषी सिद्धदर्शनम् प्रातिभात्वा सर्वम् हृदये चित्तसंवेद सत्वपुरुषयो अत्यंता संकीर्णयो प्रत्यय अविशेष भोग परार्थत्वात् स्वार्थ संयमात् पुरुष ज्ञानम् तत प्रातिभ श्रावण वेदन आदर्श आस्वाद वार्ता जायन्ते ते समाधौ उपसर्गाव्युत्थाने सिद्धयः बन्धकारणशैथिल्यात् प्रचार संवेदनाच्च चित्तस्य परशरीरा आवेशः उदानजयाज्जलपङ्ककण्टकादिषु असंग उत्क्रांतिश्च सूत्र 41 समानजयाज्ज्वलनम् श्रोत्र आकाशयो संबंध संयमात् दिव्यं श्रोत्रम् काय आकाशयो संबंध संयमात् लघुतूल समापत्ते च आकाशगमनम् बहि अकल्पिता वृत्ति महाविदेह ततः प्रकाश आवरण क्षयः स्थूल स्वरूप सूक्ष्म अन्वय अर्थवत्प संयमात् भूतजयः तत अणिमादि प्रादुर्भाव काय संपत्तद्धर्म अनभिघातश्च रूपलावण्य बलवज्र संहननत्वानि काय संपत् ग्रहण स्वरूप अस्मिता अन्वय अर्थवत्व संयमात् इंद्रिय जयः तत मनोजवित्वं विकरण भाव प्रधान जयश्च सत्वपुरुष अन्यता ख्याति मात्रस्य सर्वभाव अधिष्ठातृत्वं सर्वज्ञातृत्वं च सूत्र 51 तद्वैराग्यात् अपि दोष बीजक्षये कैवल्यम् तान्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनरनिष्टप्रसङ्गात् क्षणतत्क्रमयो संयमात् विवेकजं ज्ञानम् जातिलक्षणदेशै अन्यता अनवच्छेदात् तुल्ययो ततः प्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषयम् अक्रमं च इति विवेकजं ज्ञानम् सूत्र 56 सत्वपुरुषयो शुद्धिशाम्ये कैवल्यम् इति विभूतिपादः ओम श्री पतंजलि महामुनये नमः।